सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। 20तमः श्लोकः। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया। पदच्छेदः। किरन्तीम् अङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वाम् आधत्ते हिमकरशिलामूर्तिम् इव यः सः सर्पाणां दर्पं शमयति शकुन्ताधिपः इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया। अन्वयः। हे भगवति, यः अङ्गेभ्यः किरणनिकुरुम्बामृतरसं किरन्तीं हिमकरशिलामूर्तिमिव त्वां हृदि आधत्ते सः शकुन्ताधिपः इव दृष्ट्या सर्पाणां दर्पं शमयति सुधाधारसिरया दृष्ट्या ज्वरप्लुष्टान् सुखयति। मादनप्रयोगमुक्त्वा विषहरं ज्वरहरं च गारुडप्रयोगमाह। हे भगवति, यः साधकः अङ्गेभ्यः किरणनिकुरुम्बामृतरसं किरन्तीं हिमकरशिलामूर्तिमिव हृदि त्वामाधत्ते सः शकुन्ताधिपः इव दृष्ट्या सर्पाणां दर्पं शमयति सुधाधारसिरया दृष्ट्या ज्वरप्लुष्टान् सुखयति। यः साधकः त्वां हृदि आधत्ते सः सुखयति। कीदृशीं त्वां साधकः हृदि आधत्ते पश्यामः। हे भगवति, यः साधकः उपासकः अङ्गेभ्यः अवयवेभ्यः निजावयवेभ्यः हस्तपादादिभ्यः अवयवद्वारा किरणनिकुरुम्बामृतरसं किरणानां मरीचीनां निकुरुम्बः समूहः तस्मादुत्पन्नः अथवा सः एव अमृतरसः तं किरणसमूहामृतरसं निष्पादयन्तीं किरन्तीं मयूखसङ्घः तदेव अमृतरसं पीयूषरसम् अमृतरसं किरन्तीं वर्षन्तीं विक्षिपन्तीं श्रावयन्तीं स्त्रीलिङ्गे शत्रन्तं रूपं किं कुर्वतीम् अङ्गेभ्यः किरणनिकुरुम्बामृतरसं किरन्तीम् अमृतं वर्षन्तीं त्वां। पुनः हिमकरशिलामूर्तिमिव। हिमकरः कः? चन्द्रः। हिमः शीतलः, कराः किरणाः यस्य सः चन्द्रः। तस्य शिला अर्थात् चन्द्रकान्तशिला तस्याः मूर्तिमिव। हिमकरशिलायाः चन्द्रकान्तमणेः मूर्तिः मूर्तिं पुत्तलिकां सालभञ्जिकाम् इव चन्द्रकान्तमणिनिर्मितदेहामिव चन्द्रकान्तमणिनिर्मितप्रतिमामिव स्थितां त्वां चन्द्रकान्तसदृशच्छविम्। एतेन भगवत्याः
श्वेतरूपं ध्यानम् उक्तम्। तु कामिव हिमकरशिलामूर्तिमिव त्वां भवतीं भगवतीम् अमृतेश्वरी रूपधारिणीं हृदि हृदये मनसि आधत्ते स्मरति करोति ध्यायति मनसि हृदि स्थापयति। सः साधकः शकुन्ताधिपः इव। शकुन्ताधिपः शकुन्तानाम् अधिपः पक्षिणाम् अधिपः कः? गरुडः गरुत्मान् पक्षिराट् पक्षीन्द्रः गरुडः इव। शकुन्तः इत्यस्य अर्थः पक्षी। शकुन्ति पक्षि शकुनि शकुन्त शकुन द्विजाः इति अमरकोशे नामानि। शकुन्तला इति नामधेयं वयं श्रुतवन्तः। शकुन्तैः पक्षिभिः लाल्यते पाल्यते इत्यस्मात् शकुन्तला। निर्जने वने यस्मात् शकुन्तैः परिरक्षिता शकुन्तलेति नाम अस्याः कृतं चापि ततो मया इति महाभारते। शकुन्ताधिपः गरुडः इव इति संभावनायां। दृष्ट्या वीक्षणेन अत्र दृष्टिप्रयोगः कथितः। सर्पाणां दर्पं शमयति। गरुडः इव सर्पाणां दर्पं शमयति। भुजङ्गानां क्रौर्यं दर्पं विषजनितम् अहङ्कारं नाशयति सः साधकः। सः साधकः सर्पाणां दर्पं गरुडः इव शमयति। तु गरुडसर्पयोः शत्रुता प्रसिद्धा अस्ति। गरुडात् सर्पाणां भीतिरपि। तु सर्पाणां दर्पः नाम विषं विषमूलत्वात् सर्पदर्पः। सर्पदष्टानपि तथाविध दृष्ट्या सुखयति। सर्पाः तं विलोक्य दशदिशो यान्ति इत्यपि भयादिति भावः। सर्पः इत्यस्य दुष्टः इत्यर्थे चिन्तयामः चेत् सः साधकः दुष्टानां दर्पं शमयति इत्यर्थः। अपि च सुधाधारसिरया सुधायाः अमृतस्य आधारभूता सिरा अमृतस्यन्दनी अमृतस्यन्दिनी नाडी यस्याः तया दृष्ट्या यद्वा सुधाधारात्मिका यस्यां सिरायामिति वा। सुधाधारा च असौ सिरा च तया अमृतधारासम्पात प्रणालिकया सुधाधारसिरया दृष्ट्या वीक्षणेन लोचनेन करुणामृतं वर्षता वीक्षणेन सुधाधारसिरया दृष्ट्या। अत्र अमृतेश्वर्याः ध्यानस्य फलान्तरम् आह। एकं फलं वयं दृष्टवन्तः सर्पाणां दर्पं शमयति। इदानीं फलान्तरमाह ज्वरप्लुष्टान् सुखयति। ज्वरेण प्लुष्टान् सन्तप्तान् प्लुष्टं नाम दग्धं ज्वरसन्तप्तान् अपि दर्शनेन विज्वरं करोति सः साधकः। दीर्घरोगपीडितान् जनान् सुखयति। तस्य साधकस्य दर्शनेन एव रोगमुक्तिः भवति। सुखयति सुखिनः करोति। देव्याः आर्द्रभावः अन्तःशीतलिमा च साधकेऽपि प्रतिफलति। एवं सः साधकः विषहरं ज्वरहरं च करोति। साधकः ध्यानेन अमृतेश्वरी ध्यानेन गरुडोपमः भवति। एवं सः सर्पदर्पनाशकः भवति। गरुडदर्शनादिव सर्पदष्टाः निर्विषाः भवन्ति इति भावः। पुनः ज्वरपीडितान् जनान् अपि अमृतधारसिरया दृष्ट्या सुखयति।
अस्य ध्यानस्य अधिष्ठान देवता अमृतेश्वरी मूर्तिः ललिता। अनेन श्लोकेन गारुडप्रयोगः उक्तः। श्लोकं पठामः। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।